आयाधिन आर्याधिनेनां पदये नमो नमः ककुभाय निषङ्गिने स्तेनानां पदये नमो नमो निषङ्गिन इषुधिपदे दुष्कराणां पदये नमो नमो वञ्चते परिवञ्चते स्वायूनां पदये नमो नमो निषेणवे परिचरायारण्यानां पदये नमो नमः श्रुताविभ्यो जगागुं दभ्यो विष्णुतां पदये नमो नमो सनभ्यो नक्षत्ररुद्राणां पदये नमो नमो श्रेष्ठवेरिचराय विञ्चानां पदये नमो नमः इषुमभ्यो तन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदिभ्यश्च वो नमः नमः आर्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रिगोहदेभ्यश्च वो नमो नमो गत्सेभ्यो वृक्षपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्याक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथगाभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यश्रेभ्यो निषादेभ्यश्च वो नमो नमः ईशगद्भ्यो तन्वगद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपदेभ्यश्च वो नमः नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपत्तिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च विविष्टाय च नमो वेणुस्तमाय च शुभने च नमो हस्माय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चादिराय च नमः शीघ्राय च शीघ्राय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिष्ठवाय च नमः आशुषेणाय चाचरथाय च नमः शूराय चावबिन्दने च नमः बल्मने च वदोन्दने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दभ्याय च अनन्याय च नमो दुष्णवे च प्रवृताय च नमो दोताय च प्रहिताय च